Hello friends, I am Ariyash and this is my first YouTube video. Today I'm at a temple and I'm gonna say Ganpati Stotra. Shri Ganeshaya Namaha. Narada Uvacha Pranamya Shirasa Devam Gauri Putram Vinayakam Bhaktavasam Smare Nityam Ayuh Kamartha Siddhaye Pratamam Vagratundam Cha Ekadantam Dvitiyakam Tutiyam Krishna Pingakcha गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशे तानि नामानि त्रिसन्ध्यमेव पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यान् धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशयः अष्टभ्य ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं गणेशस्तोत्रं सम्पूर्णम्।